व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्गनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य यत् सूत्रं तदस्य तदस्मिन् स्यादिति संपूर्णतया व्याख्यातं नासीत्, किञ्चिदंशः अवशिष्टः वर्तते। तद्विषये पूर्वं विचार्यते। अनन्तरम् आर्हा दगो पुच्छ संख्या परिमाण ठक इति सूत्रविषये विचारः भविष्यति। तत्र पूर्वदिने अयं विचारः भवन्नासीत् यत् विवक्षा द्विधा वर्तते, प्रयोक्तृविवक्षा लौकिकी विवक्षा। तत्र प्रयोक्तृविवक्षा इति विषये उक्तमासीत् प्रयोक्ता हि मृदिव्या स्निग्धया श्लक्षणया जिह्वया मृदून् स्निग्धान् श्लक्षणान् शब्दान् प्रयुङ्क्ते। तो यह प्रयोक्ता शब्द प्रयोक्ता यह वर्तते स मृदिव्या स्निग्धया श्लक्षणया जिह्वया देवचरण जिह्वया भवति इति कृत्वा एतानि विशेषणानि जिह्वायाः वर्तन्ते। मृदिव्या स्निग्धया श्लक्षणया जिह्वया। एवं कथं भूतान् शब्दान् उच्चारयति? मृदून् स्निग्धान् श्लक्षणान् शब्दान् प्रयुङ्क्ते। तत्र मृदून् इत्यस्य अर्थः कैयटेन अपभ्रंशान् इत्युक्तवान्। अपभ्रंशान् इत्युक्ते भाषाशब्दाः। तत्र संस्कृतभिन्नाः सर्वा अपि भाषाः अपभ्रंशत्वेन कथ्यन्ते, भाषाशब्देनापि कथ्यन्ते इति अपभ्रंशशब्दस्य तात्पर्यम्। अपभ्रंशो नाम संस्काररहिता भाषा या वर्तते सा अपभ्रंशभाषा वर्तते। तो संस्कार सहिता भाषा केवलं संस्कृत भाषा वर्तते। तद्भिन्नाः सर्वा अपि भाषाः तत्र असंस्कृताः इति कृत्वा अपभ्रंशाः इत्यनेन ताः उच्यन्ते इति कृत्वा अत्र मृदून् अपभ्रंशान् शब्दान् इति तस्य तात्पर्यं भवति। यतो हि प्रयोक्ता यथा इच्छति तथैव कार्यं करोति, शब्दान् प्रयुङ्क्ते तथैव सः। तस्मात् हेतोः एवं भूतः विचारः अत्र कैयटेन उपस्थापितः प्रयोक्तृविवक्षा इति विषये। लौकिकी विवक्षा या भवति यत्र प्रायस्यः सम्प्रत्ययः, यत्र प्रायः इति पदस्य प्रयोगः भवति। तो एवं प्रायः इति प्रयोगत्वं यत्र वर्तते तत्र लौकिकी भवति। यतो हि तत्र निश्चयेन नोच्यते एवं भवत्येव एवं रूपेण सर्वत्र भवति। यतो हि तत्र
कदाचित् तत्कार्यं तथैव प्रतिपद्यते कदाचित् नैवापि प्रतिपद्यते इत्युक्तः तत्र प्रायः इत्युच्यते। प्रायः इत्थं भवति, प्रायः इत्थं क्रियते। एवं रूपेण प्राय इति शब्दस्य प्रयोगः तथा भवति। एवं अतएव अत्र यत्र प्रायस्य संप्रत्ययः प्रायः इति लोको व्यपदिश्यते इत्येवं रूपेण अत्र प्रयुक्तवान् भाष्यकारः प्राय इति विषये। एतद् विषये तत्र प्रयोगोऽपि दत्तः वर्तते। न च प्रासादो देवदत्तस्य स्यात् प्राकारो नगरस्य स्यात् इत्यत्र उत्पद्यमानेन प्रत्ययेन प्रायस्य संप्रत्ययः स्यात्। किन्तु एवं दृश्यते प्रासादो देवदत्तस्य प्राकारो नगरस्य इत्यत्र उत्पद्यमानेन प्रत्ययेन प्रायस्य संप्रत्ययः स्यात्। प्रायस्य संप्रत्ययः न भवति, अत्र तु निश्चयः भवति अयं प्रासादः देवदत्तस्य एव, अयं प्राकारः नगरस्य एव इति संप्रत्ययः भवति। तु प्रायस्य संप्रत्ययः न भवति, किन्तु अन्यत्र तथा स्वरूपं भवति। न च प्रासादो देवदत्तस्य स्यात् प्राकारो नगरस्य स्यात् इत्यत्र उत्पद्यमानेन प्रत्ययेन प्रायस्य संप्रत्ययः स्यात्। अत्र न भवति, किन्तु अन्यत्र प्राय संप्रत्ययः दृश्यते। एवं अत्र विचारः यः भाष्यकारस्य सञ्जातः तस्मिन् विषये कैयटः तत्र सम्यक्तया विचारितवान्। तत्रैव तत्र व्यवहार विषये प्रतिपादितं तेन। अत्र नागेशभट्टः अपि कैयट व्याख्यानं स्वरीत्या व्याख्याति। यथा अत्र कैयटः अथवेत्यादिना अत्र विचारितवान्। तत्र यतोहि अत्र कैयटस्य यः विचारः अत्र सञ्जातः तस्मिन् विषये अयं विचारः तस्य सम्प्राप्तः। यतोहि अत्र भाष्यकारः अपि तथैव तैव रीत्या अत्र व्याख्यानं कृतवान्। अत्र यः भाष्ये उदाहरणविशेषः सञ्जातः प्रासादो देवदत्तस्य स्यात् प्राकारो नगरस्य स्यात् इति विषये अपि चिन्तनं जातं यत् अत्र लिङ्लकारः कस्मिन् अर्थे वर्तते, संभावनायां वर्तते, शक्यार्थे वा वर्तते इत्यपि विचारः अत्र सञ्जातः यस्मिन् विषये पूर्वदिने प्रतिपादितम् आसीत्। अधुना तत्र विषये अथवेति प्रतीकमादाय नागेशभट्टः अत्र कथयति तत् एकदेशिनः इत्यर्थः। सः विचारः यः वर्तते सः सिद्धान्तविचारः नास्ति, एकदेशीविचारः भवति। न सिद्धान्तिनः अज्ञानकल्पनायुक्तः, यतो हि सिद्धान्ती यः भवति सः अज्ञानयुक्तां कल्पनां न करोति इत्यर्थः। प्रसंगान्तरेण इति यत्र वाक्यं वर्तते अत्र यद्व्याख्यानमाह कैयटः अथवा तदर्थग्रहणमत्र नानुवर्तते इति करणेन अनिष्टनिवृत्तेः साधयिष्यमाणत्वात्
पूर्वसूत्रे तु भाष्यकारेण इति करणपरामर्शेन प्रसंगान्तरेण तदर्थग्रहणस्यैव अनुवृत्तिः दर्शिता न तु असौ सिद्धान्तः इति विषये अत्र नागेशभट्टः कथयति औपध्येये तदर्थग्रहणानुवृत्तौ अपि प्रत्ययस्य स्वार्थिकत्वव्युत्पादन प्रसंगेन इत्यर्थः। प्रसंगान्तरेण इत्यस्य तात्पर्यं भवति। यतोहि अत्र उपधि शब्द विषय उक्तव्यः, तत्र विचारः सञ्जातः। उपधिः रथाङ्गम् इत्युक्तं तत्र। तो औपधेये तदर्थग्रहण अनुवृत्तौ अपि प्रत्ययस्य स्वार्थिकत्व व्युत्पादन प्रसंगे यदा प्रत्ययः प्रकृत्यर्थमेव ब्रूते, स्वार्थिकः प्रत्ययः भवति यः प्रकृत्यर्थं ब्रूते, कमपि भिन्नम् अर्थं न ब्रूते, तदा स प्रत्ययः स्वार्थिकः भवति। स्वार्थे प्रकृत्यर्थे भवः इति स्वार्थिकः इति तस्य तात्पर्यं जायते। तत्र पुनः प्रश्नः भवति, ननु शक्यार्थे लिङ्गः शक् लिङ् च इति सूत्रेणैव सिद्धे वक्तव्योक्तिः असंगता इति धिया अत्र एतस्मिन् विषये यः कैयटः सः तत् शक्यार्थे इत्यस्य व्याख्यां कृतवान् स्याच्छक्यार्थे इति पठितव्यम् एवं रूपेण कथितवान्। अर्थात् यत् प्रथमासमर्थं तत् चेत् शक्यार्थकः स्यात् पदबोध्यम् इत्यर्थः। इत्यस्य तात्पर्यमाह तदस्य शक्यम् इत्यर्थे प्रत्ययः वक्तव्यः इत्यर्थः। तदस्य शक्यम् इत्यर्थे सः प्रत्ययः कथनीयः। एवञ्च अविकारिकारणे एव अयं प्रत्ययः इति नोक्तदोषः। अविकारिकारणे अर्थात् विकारिकारणे नास्ति। विकारिकारणं कुत्र भवति? यत्र विकृति प्रकृति भावः कथ्यते तत्र अविकारिकारण इति विषये तत्र यत्र प्रकृति विकृति भावः नास्ति तद्विषये एव उच्यते। एवञ्च अविकारिकारणे एव अयं प्रत्ययः इति नोक्तदोषः। तदा दोषः न, यतोहि विकृति प्रकृति भावः तत्र न गृहीतः वर्तते। तत्र संभावना विषयत्व स्वामी भावस्यैव प्रतीतिः। यतोहि देवदत्तस्य प्रासादो देवदत्तस्य अत्र कस्य प्रतीतिः भवति? स्वस्वामी भावस्य प्रतीतिः भवति। प्रासादस्य स्वामी भवति देवदत्तः, देवदत्तस्य स्व भवति प्रासादः। एवमेव प्रतीतिः जायते प्रासादो देवदत्तस्य इत्युक्त्या। अतएव अत्र उच्यते यत् अत्र तत्र संभावित विषयः स्वस्वामी भावस्यैव संभावित विषयस्य स्वस्वामी भावस्यैव प्रतीतिः न तु कारणस्य कस्यचित् प्रतीतिर्भवति। अग्रे तावत् इदानीमेव इति प्रतीकं वर्तते। इदानीमेव नैवं शक्यम् इदानीमेव युक्तं न उपाधिर्भवति विशेषणेन वा सवा विशेषणम् इति कथनं भाष्यकारस्य वर्तते। यस्य तात्पर्यम् इदानीमेव इति प्रतीकमादाय चिरवृत्तमपि वस्तु बुद्ध्याभावित्वात् प्रत्यासन्नम् इव प्रतीयते इति कैयटः व्याख्यातवान्। तस्मिन् विषये नागेशभट्टः तत्र कथयति, यतोहि अग्रेपि भाष्यकारस्य पंक्तेः व्याख्यानम् अत्र वर्तते कैयट विहितं यत् उपदेशो नास्ति इत्यत्र यत् इदम् उक्तं प्रायग्रहणात् असंज्ञामपि घञ् भवति, प्रायवचनात् संज्ञायामेव घञ् स्याद् वा न वा इति न हि उपाधिर्भवति विशेषण विशेषणं तत्र हि घञ् विधेयत्वात् प्रधानं तस्यैव प्रायग्रहणं संज्ञाग्रहणं च विशेषणं न्यायम् इत्येव रूपेण व्याख्यातम्।
अग्रे तावत् न तु संज्ञायाः प्राग्रहणं विशेषणं परार्थस्य स्वसंस्कार प्रत्पत्तौ अयोग्यत्वात्। अत्र परार्थस्य इति प्रतीकमादाय अत्र नागेशः कथयति परविशेषणत्वेन प्रतीतस्य, परविशेषणत्वेन प्रतीतस्य अत्र परार्थत्वं जायते, यतो हि यानि विशेषणानि उपाधयश्च ये सन्ति ते सर्वे तत्र परार्थत्वेन अत्र विशेषणभूताः वर्तन्ते। अतः तेषां विशेषणत्वेन ग्रहणं भवति, विशेषत्वेन ग्रहणं भवति, विशेषणस्य च विशेषणम् उपाधेश्च उपाधिर्नाङ्गीक्रियते, यतो हि विशेषणस्य विशेष्य संपोषकत्वात् न तु विशेषणं विशेषणं संपोषयति। यथा राजसेवकस्य राजसेवाकरणकाले स्वसेवककृतसेवया संस्काराभावः। यथा राजसेवकः राज्ञः सेवां करोति, कस्यचित् अपरस्य राजसेवकस्य तत्र सेवां न विदधाति इति नागेशभट्टः प्रतिपादयति। राजसेवकस्य राजसेवाकरणकाले स्वसेवककृतसेवया संस्काराभावः। एवं तथैव अत्रापि यदा विशेषणं कस्यचित् विशेष्यस्य तत्र विषये वर्तते, तदा कस्यचित् अन्यस्य विशेषणस्य विशेषणं न भवति इति तात्पर्यं भवति। अत्र एका पंक्तिः या वर्तते तत्र कैयटस्य, तत्र कैयटः प्रतिपादयति यत् एकेति एव रूपेण तत्र एक विषय एक शब्दः अत्र कथितः वर्तते एकवाक्यत्वात्। एकेति इत्यर्थः एकवाक्यत्वात्। संज्ञायाः प्रायग्रहणं विशेषणं परार्थस्य विशेषो संस्कार प्रत्यक्तौ अयोग्यत्वात् शब्देन परार्थापन्यस्यैव प्रत्यायनात्। अर्थात् पारार्थ्यापन्नः एव शब्दः विशेषणत्वेन अंगीक्रियते एकवाक्यत्वात्। एकवाक्यत्वात् इति वाक्यस्य व्याख्यानं विदधाति नागेशः घय विध्येकवाक्यतापन्नत्वात्। यतो हि अत्र संज्ञायां यत्र घय प्रत्ययस्य विधानं भवति तद्विषये अत्र यः प्राय इति शब्दः स संज्ञायाम् इत्यस्य विशेषणं वर्तते, घय इत्यस्य वा विशेषणं वर्तते इति विषये तादृशं चिन्तनं तत्र आयातम्। तद्विषये एव अत्र एतत् चिन्तनं वर्तते। अत्र अग्रे यः विचारः वर्तते कैयटस्य यत् अर्थविशेष उपाधिस्तदन्तवाच्य समान शब्दो यः। अत्र तदन्तवाच्यः इत्यस्य प्रत्ययान्त शब्दवाच्यः, समान शब्दः इत्यस्य समानाधिकरण शब्दः। यथा अत्र धृति हरिः पशुः, अत्र समानाधिकरण शब्दः भवति। अत्र कर्तुः प्रत्ययेन अभिधानात् पशोः उपाधित्वं भवति। अग्रे तावत् अनुपाधिः अतो अन्यः, अन्यः अर्थात् प्रत्यय अवाच्यः व्यधिकरणश्च। तत्र यः अन्यः सः अनुपाधिः भवति। यथा गार्गिकया श्लाघते, तो गार्गिकया श्लाघते अत्र प्रत्यय अवाच्यः अयं वर्तते, व्यधिकरणश्च वर्तते। अतः अत्र
तथा न वर्तते इत्यर्थः। अर्थात् उपाधित्वं तस्य नास्ति। अनुपाधि अतोन्य श्लाघादि विशेषणं यद्वत् यथा अत्र गारिका श्लाघते इत्यत्र वैयाधिकरणे वर्तते। अग्रे तावत् यह विचारः नागेशस्य वर्तते यत् विशेषण संबंधानुभवे प्रधानत्वं तस्य स्यात् न तु उपाधित्वं। विशेषण संबंधानुभवे प्रधानत्वं अर्थात् विशेषत्वं स्यात्, तत्र उपाधित्वं न भवितुमर्हति। प्रतीत काले एव तस्य पारार्थ्यम् अवगतम् इति कुतो विशेषण संबंध। यतो हि यदा उभयोः शब्दयोः अर्थप्रतीतिर्भवति तदा कस्य विशेषता कथ्यते, केन वा कथ्यते इति विचारः भवति। यस्य विशेषता कथ्यते तद् विशेषं, येन कथ्यते तद् विशेषं इति विचारः भवति वाक्यार्थ विचार समये। अनन्तरं शब्दबोधः भवति। अतएव अत्र कैयटः कथयति प्रतीत काले एव तस्य पारार्थ्यम् अवगतम्। पारार्थस्य अवगतत्वात् सः शब्दः विशेषण शब्दः भवति। यदर्थः सः शब्दः उच्यते तद् सः शब्दः विशेष्यः भवति। एवम् एतस्य तात्पर्यं प्रतीतिकाले अनेन ज्ञायते। अत्र विषये नागेशः अत्र कथयति आख्यातं तद्धितार्थस्य यत् किञ्चिदुपदर्शकं गुणप्रधानभावस्य तत्दृष्टो विपर्ययः। अर्थात् तद्धितार्थस्य यत् किञ्चित् उपदर्शकम् आख्यातं, तद्धितार्थस्य यत् किञ्चित् उपदर्शकं बोधकम् आख्यातं तिङन्तं पदं वर्तते, तत्र गुणप्रधानभावस्य विपर्ययः दृष्टः। गुणप्रधानभावस्य क्वचित् आख्यातामपि आख्यातस्य विशेषणं भवति। यथा पचति भवति, पचति भवति इत्यत्र अत्र पचति इति शब्दः पाकक्रियाबोधकः भवति इति अत्र सत्ताबोधकः। तत्र भवति क्रियाकर्तृका सत्ता इति तस्य शाब्दबोधः जायते पचति भवति इत्यस्य। अत्र पचति इति भवति क्रियायाः विशेषं भवति। पचति इति भवति क्रियायाः विशेषणं भवति, भवति इति विशेषं भवति। एवमेव अस्य तात्पर्यं यत् किञ्च तत्र गुणप्रधानभावस्य विपर्ययः दृष्टः। किन्तु देवदत्तः ओदनं पचति इत्यत्र पचति इति तत्र किं भवति, विशेषं भवति। यतो हि वैयाकरणमते व्यापारविशेषकः शाब्दबोधः भवति इति तात्पर्यं वर्तते। तत्र यथा अत्र प्रयोगः भवति तद्वहति रथ युगप्रासङ्गे इति अत्र वर्तते सूत्रं तद्धित प्रकरणस्य। तो अत्र एतस्मिन् सूत्रे किमस्ति, कथयामि तावत्। यथा अत्र रथं वहति, युगं वहति, तो रथं वहति इति रथ्यः। तो अत्र रथ्यः इत्यत्र यत् प्रत्ययः विहितः वर्तते सः आख्यातं कथयति। अतएव तो तद्धितार्थस्य यत् किञ्चिदुपदर्शकम् आख्यातं वर्तते। यथा रथं वहति रथ्यः इत्यत्र वहति इति आख्यातं तद्धितार्थस्य उपदर्शकं वर्तते। अतः अत्र
गुणप्राधान भावस्य विपर्ययः दृश्यते। एवं अत्र एवं भूतः प्रयोगः अत्र भवति। एवमेव अन्यत्रापि तथा प्रयोगः वर्तन्ते यत्र एवं भूतः स्वरूप विशेषः दृश्यते। अत्र शक्योत्पत्ति कर्तृवाचक प्रथमान्तात् अस्य इत्यर्थे अत्र प्रत्ययः वक्तव्यः भवति। एवं तत्र शक्यत्वम् असधात्वर्थोत्पत्ति विशेषणं तस्याश्च उपस्थिति काले एव कर्तृविशेषणतया उपस्थितिः न तत्र विशेषणान्वयः। एवमेव अन्यत्रापि प्रोक्तम्। अग्रे तावत् भाष्यकारः कथयति यत् देवं नार्थः स्यात् ग्रहणेन नहि प्रसादो देवदत्तस्य प्राकारो नगरस्य इत्यत्र उत्पद्यमानेन प्रत्ययेन प्रायस्य सम्प्रत्ययः भवति। अत्र प्राय सम्प्रत्ययः न भवति। नहि प्रसादो देवदत्तस्य प्राकारः नगरस्य इत्यत्र उत्पद्यमानेन प्रत्ययेन अत्र प्रायस्य सम्प्रत्ययः स्यात्। नहि प्रायस्य सम्प्रत्ययः भवति। अत्र प्रायस्य सम्प्रत्ययः अर्थात् प्रायः देवदत्तस्य प्रासादो देवदत्तस्य प्रायः नगर प्राकारो नगरस्य एवं रूपेण प्रतीतरणं भवति। एतद्विषयेपि कैयटः प्रतिपादयति प्रायस्यः समग्रकल्पस्य, प्रायस्यः इत्यस्य अर्थः भवति समग्रकल्प्यस्य, अर्थात् यत् कल्पितं स्वरूपं वर्तते तस्य सर्वस्य इत्यर्थः। तस्माद् यत्रार्थे लोकाः शब्दान् प्रयुङ्क्ते तदर्थाभिधायिनः एव शास्त्रेण अनुविधीयन्ते। किं तात्पर्यम् एतस्य वाक्यस्य? शब्दप्रयोगकर्तारः लोकाः वर्तन्ते। लोकाः अर्थात् लोके भवाः, लौकिकाः, लोके जनाः, लोकाः लोक्यन्ते, दृश्यन्ते सम्पूर्णं वस्तु, यैः ते लोकाः जनाः इत्यर्थः। एवमत्र लोकशब्दः जनसामान्यवाची भवति। अतएव तस्मात् यत्रार्थे लोकाः शब्दान् प्रयुञ्जते तदर्थाभिधायिनः एव शब्दाः शास्त्रेण अनुविधीयन्ते, अर्थात् तेषां शास्त्रेण तादृशः संस्कारः क्रियते। यतोहि वैयाकरणानाम् एकः सिद्धान्तः वर्तते, प्रयुक्तानाम् अन्वाख्यानं न अप्रयुक्तानाम्। तो केषां प्रयुक्तानां शब्दानाम् अन्वाख्यानं वैयाकरणाः कुर्वन्ति? तो ये शास्त्रविदः, महर्षयः सन्ति, विद्वांसः सन्ति, आप्ताः सन्ति। तेषां प्रयुक्ताः ये शब्दाः तयेव प्रमाणत्वेन अङ्गीकृताः भवन्ति, तेषामेव अन्वाख्यानं वैयाकरणाः कुर्वन्ति इति तात्पर्यं वर्तते। अतएव बहुषु स्थलेषु अनभिधानात्मा एवं रूपेण कैयटेन, नागेशेन, भाष्यकारेण च तथा कथितं वर्तते। एवमेव अत्र कैयटः कथयति तस्माद् यत्रार्थे लोकः शब्दान् प्रयुञ्जते तदर्थविधायिनः एव शब्दाः शास्त्रेण अनुविधीयन्ते। कथमिति? प्रयोगमूलत्वाद् व्याकरणस्मृतेः। व्याकरणस्मृतिः, व्याकरणशास्त्रं स्मृतिशास्त्रमपि कथ्यते। तत्र वाक्पदीकारेणापि कथ्यते। सैषा व्याकरणस्मृतिः इति भर्तृहरिणा कथितम् एकस्यां कारिकायां। तथैव अत्र स्मारयति तत्र प्रदीपकारोऽपि प्रयोगमूलकत्वात् व्याकरणस्मृतेः। अयमेव न्याय्यः क्वचित् इति करणेन उपसंगृह्यते। इति करणेन तत्र यत् इति करणं वर्तते, क्व इति करणं वर्तते, सूत्रे इति करणं वर्तते, तदस्य तदस्मिन् स्यात् इति, अत्र इति करणं वर्तते सूत्रे। अतएव अत्र
इति शब्दः तथा सूच्यते इति करणेन अयमेव न्यायः क्वचित् इति करणेन उपसंगृह्यते। तत्र इति शब्दः हेत्वर्थः सन् विवक्षाम् अनुसार्य तत्र नाम सूत्रे या इति शब्दः वर्तते तदस्य तदस्मिन् स्यात् इति सूत्रस्वरूपं सम्पूर्णं वर्तते। यस्य व्याख्यानं साम्प्रतं चलति। तत्र इति शब्दः किमर्थः तद्विषये एव अत्र उच्यते। इति शब्दः हेत्वर्थः सन् विवक्षाम् अनुसार्यते, अर्थात् यादृशी विवक्षा वक्तुः भवति तस्य अनुसरणं कारयति इत्यर्थः। योऽयमर्थः तदस्य तदस्मिन् स्यात् इति तदर्थ प्रत्यायनाय यदा विवक्षा भवति अतो हेतोः अयमर्थः प्रत्योत्पत्ति निमित्तत्वेन आश्रीयते इति एतस्य सूत्रस्य तात्पर्यमायाति। पुनः शृण्वन्तु। अत्र एतस्य सूत्रस्य तदस्य तदस्मिन् स्यादिति सूत्रस्य अर्थः कः वर्तते। तो यह अयम अर्थः तदस्य अर्थात प्रथमान्तात् अस्य इत्यर्थे, प्रथमान्तात् अस्मिन् प्रथमान्तात् अस्य इति, प्रथमान्तात् अस्मिन् इति एवं रूपेण अर्थ प्रत्ययेन या यदा विवक्षा भवति अतः हेतोः अयम अर्थः प्रत्योत्पत्ति निमित्तत्वेन आश्रीयते तत् प्रत्योत्पत्तिः जायते इत्यर्थः। अथवेत्यादिना भिन्नं स्वरूपं तस्य प्रतिपादयति अर्थस्य, अथवा एवं अर्थवृत्तिः अर्थात् अर्थस्य स्वरूपम् एवं वर्तते। इति शब्दः विवक्षाम् अनुसारयति, इति शब्दः तत्र विवक्षां कथयति। एवं यदि लोकस्य विवक्षा भवति तत्र प्रत्ययः, अर्थात् तस्मिन् अर्थ विशेषे यदा लोकस्य विवक्षा अर्थात् तस्मिन् अर्थ विशेषे लोकाः तं शब्दं प्रयुञ्जते तदा तत्र तस्मिन् अर्थे प्रत्ययः भवति इत्यर्थः। न च लोकस्य प्रासादः देवदत्तः स्यात् इत्यर्थस्य प्रतिपादनाय प्रासादीयः देवदत्तः इति शब्द प्रयोगात् प्रयोगेच्छा भवति। अत्र लोकस्य लोके स्थितस्य जनस्य प्रासादो देवदत्तस्य स्यात् इति विग्रहे या एवं भूतायां विग्रहावस्थायाम् अत्र प्रासाद शब्देन छ प्रत्यय कृते सति प्रासादीयः देवदत्तः इति प्रयोगः न कुत्रापि दृश्यते। प्रासादः देवदत्तस्य स्यात् इत्यर्थे प्रासाद शब्दात् छ प्रत्यय कृते सति प्रासादीयः देवदत्तः एवं भूतः प्रयोगः न कुत्रापि केन कृतः वर्तते, केनापि आप्तेन तथा प्रयोगः न कृतः वर्तते। अतः लोके तस्य प्रसिद्धिरेव नास्ति। अतः यदा प्रसिद्धिरेव नास्ति तादृश प्रयोगस्य शब्द प्रयोगस्य इच्छापि न भवति। अतएव अत्र कैयटः कहते न च लोकस्य प्रासादो देवदत्तस्य स्यात् इत्यर्थस्य प्रतिपादनाय प्रासादीयः देवदत्तः इति शब्द प्रयोगे इच्छा भवति। अत्र भवाद्यर्थ प्रतिपादनाय एव तच्छब्द प्रयोगः। अत्र भवाद्यर्थ प्रतिपादनायैव एतत् शब्द प्रयोगः। अर्थात् भवाद्यर्थस्य अर्थात् तत्र विद्यमानस्यैव अर्थस्य प्रतिपादनाय तस्य शब्दस्य तादृशः प्रयोगः लोके दृश्यते। तो एवं रूपेण एतस्य भाष्यग्रन्थस्य व्याख्यानं कैयटेन सम्यक्तया विहितं वर्तते। अग्रे तावत् सूत्रं वर्तते आर्हादगोपुच्छ संख्या परिमाणात् ठक्। एतस्य सूत्रस्य अर्थं तत्र प्रतिपादयति काशिकाकारः। सः कथयति तदर्हति इति वक्ष्यति। तदर्हति इति सूत्रम् अग्रे वर्तते। प्रथमान्तात् अर्हति इत्यर्थे प्रत्ययाः भवन्ति इति तस्य सूत्रस्य अर्थः वर्तते। अत्र तदर्हति इत्यस्य सम्बन्धः वर्तते। तो आर्हत् अर्थात् तदर्हति इति सूत्रात् प्राक् एतस्मात् अर्ह संशब्दनात्
यान इति ऊर्ध्वम अनुक्रमिष्यामः तत्र ठक प्रत्ययः तेषु अधिकृतः वेदितव्यः। अर्थात तदर्हति इति सूत्रात् प्राक् ठक प्रत्ययस्य अधिकारः भवति इति तात्पर्यं वर्तते। आर्हादगोपुच्छ संख्या परिमाणात् ठक इति सूत्रस्य। परन्तु क्वचित् एतत् ठक न भवति। कुत्र न भवति? गोपुच्छ शब्दात्, संख्यावाचकात् शब्दात्, परिमाणवाचकात् शब्दात् एतान् वर्जयित्वा इत्युक्तं वर्तते। अर्थात् गोपुच्छादीन् वर्जयित्वा तत्र न भवति। अपि च यतोहि आ इति बहुषु अर्थेषु वर्तते। ईषदर्थे क्रियायोगे मर्यादा विधौ च यत् एतमात्रं गीतं विद्याद् वाक्यस्मरणयोरनित् रंगित। तो एवं रूपेण ईषदर्थे क्रियायोगे मर्यादा अविविधौ वाक्यार्थे स्मरणार्थे एवं बहुषु अर्थेषु आंग इत्यस्य आ इत्यस्य स्थितिः वर्तते। अत्र आर्हात् इत्यत्र यः आ वर्तते सः कस्मिन् अर्थे वर्तते? एतद्विषये वदति काशिकाकारः, कथयति अविधौ वा अयम् आकारः। अविधौ इत्यर्थ तो तेन विना मर्यादा तत्सहिता अभिविधि। अर्थात तदर्हति इति सूत्रं व्याप्य ठक प्रत्ययस्य अधिकारः वर्तते, न तु तदर्हति सूत्रात् प्राक् इत्यर्थः। यतो अविधि तत्सहिता भवति, तेन तदर्हति इति सूत्रम् अभिव्याप्य अर्थात तदर्हि सूत्र पर्यन्तं ठगाधिकारः वर्तते, ठक् प्रत्ययस्य अधिकारः वर्तते इति तात्पर्यमायः। अतएव अत्रुच्यते अविधौ वा अयम् आकारः तेन अर्हत्यर्थोऽपि ठग् भवत्येव। ठञ् अधिकार मध्ये तदवादः ठग् विधीयते। यद्यपि तत्र ठञ् प्रत्ययस्य अधिकारः वर्तते, प्राग्वहते ठञ् इति सूत्रात् अत्र ठञ् प्रत्ययस्य अधिकारः वर्तते, किन्तु ठञ् प्रत्ययस्य अधिकार मध्येपि अत्र तदवादः ठक् प्रत्ययः विधीयते। अत्र उभयत्र ठक् प्रत्यय कृते सति ठञ् प्रत्यय कृते सति कः भेदः? रूप सिद्धि तथैव भवति इत्यपि काचन जिज्ञासा भवतु बर्हि तत्र एवं वक्तव्यं। यः ठक् प्रत्ययान्तः शब्दः वर्तते, यश्च ठञ् प्रत्ययान्तः शब्दः वर्तते, उभयत्र अत्र स्वर विषये तत्र भिन्नता वर्तते। यत्र ठञ् प्रत्ययः तत्र इनित्यादिर्नित्यम् इति सूत्रेण सः शब्दः आद्युदात्तः भवति। यत्र च ठक् प्रत्ययः वर्तते तत्र किति च इति सूत्रेण तत्र कार्यं भवति। किति च इति सूत्रं किं करोति इति तावदुच्यते। तत्र कितः इति सूत्रं तत्र अन्तोदात्तं विदधाति। कितः तद्धि तस्य अन्तः उदात्तः भवति। तो यह नित प्रत्ययान्तः शब्दः स नित्यादिर्नित्यम् इति सूत्रेण अद्युदात्तः, किन्तु यह कित प्रत्ययः वर्तते विशेषतः तद्धित प्रत्ययः, तर्हि कित प्रत्ययान्तः कित तद्धित प्रत्ययान्तः शब्दः अन्तोदात्तः भवति कितः इति सूत्रेण इति विचारः तत्र वर्तते। अतः अत्र स्वरे भेदः भवति, प्रयोगे तत्र भेदः न भवति। ठञ् प्रत्ययान्तो शब्दः तथैव भवति, ठक् प्रत्ययान्तो शब्दः तथैव वर्तते, किन्तु स्वरे भेदः वर्तते। अतएव अत्रुच्यते ठञ् मध्ये तदपवादः ठग् विधीयते। वक्षति तेन क्रीतं नैष्किकं, निष्केन क्रीतं नैष्किकं, पणेन क्रीतं पाणिकम् एवं भवति। अत्र अगो पुच्छ संख्या परिमाणादिति किमर्थं
अत्र अगोपुच्छ इत्यादि उक्तं वर्तते तर्हि कारणं वर्तते गोपुच्छेन क्रीतं गौपुच्छिकम् अत्र ठय प्रत्ययः ठक् प्रत्ययः न भवति किन्तु ठय प्रत्ययः भवति एवं संख्या विचारः अत्र साष्टिकम् तो अत्र षष्टि इत्यनेन क्रीतं वर्तते प्रस्थेन क्रीतं वर्तते एवं क्रौडबिकम् अत्र परिमाणिवाचक तत्र कौडबिकं कुडबिकेन क्रीतम् एवं अत्र वर्तते ठय प्रत्ययः अत्र भवति संख्या परिमाणयोः को विशेषात्रापि विचारः भवति यतोहि संख्या अपि तत्र परिमाणं कथयति परिमाणवाचकः ये शब्दः तेपि परिमाणं कथयन्ति उभयत्र कः भेदः तद् उच्यते भेदगणनं संख्या एकत्वादि तत्र संख्या किं करोति भेदगणनां करोति कति जनाः कति नार्यः कति वस्तूनि कति गावः एवं रूपेण संख्या विषये प्रश्नः भवति एकत्वादि संख्या विषये तो भेदगणनं संख्यायाः स्वरूपं वर्तते गुरुत्वमानम् उन्मानं पलादिः अगुरुत्वमानं तत्र भारः कीदृशः वर्तते तस्य व्यासः कीदृशः वर्तते तो व्यासमाप विषये गुरुत्वमाप विषये तद्वाचकः शब्दः परिमाणवाचकः शब्दः कथ्यते अतएव गुरुत्वमानम् उन्मानं पलादिः आयाममानं प्रमाणं वितस्त्यादि आरोह परिमाणमानं परिमाणं प्रस्थादि तत्र संख्या भेदगणनं कार्यं वर्तते गुरुत्वमानं यत्र भारस्य तत्र स्थितिर्ज्ञायते येन तत् उन्मानं पलादिः परिमाणवाचकः शब्दः भवति एवम् आयाममानं कति विस्तारः वर्तते कियान् विस्तारः तद्विषये अत्र वितस्तिः हस्तः एवं रूपेण तस्य गणना क्रियते तो आयाममानं प्रमाणं वितस्त्यादि आरोह परिमाणमानं प्रस्थादि तो एवं भेदः भवति अतएव अत्र पद्यमपि वर्तते ऊर्ध्वमानं किलोन्मानं परिमाणं तो सर्वतः आयामस्तु प्रमाणं स्यात् संख्या बाह्या तो सर्वतः तो ऊर्ध्वमानं अर्थात तत्र आयाममानं किलोन्मानं अर्थात भार विषये यन्मानं वर्तते परिमाणं तो सर्वतः है एवं तस्य गुरुत्वमानम् इत्यादि रूपेण तत्र परिमाणं सर्वत्र वर्तते आयामस्तु प्रमाणं स्यात् यत्र आयाम विषये गणना क्रियते तत्र प्रमाणत्वं भवति संख्या बाह्या तु सर्वतः संख्या एतेभ्यः सर्वेभ्यः बाह्या वर्तते अतः उभयोः एकत्वं नास्ति भिन्नत्वम् एव वर्तते इति ज्ञातव्यम् एवं रूपेण काशिकाकारः एतस् सूत्रस्य व्याख्यानम् आह अधुना भाष्यदृष्ट्या विचारः क्रियते भाष्यकारः अत्र किं प्रतिपादयति किमर्थं संख्यायाः पृथग्ग्रहणं क्रियते न संख्यापि परिमाणमेव तत्र परिमाण पर्युदासेन पर्युदासः भविष्यति इति जिज्ञासा वर्तते संख्यायाः पृथग्ग्रहणस्य का आवश्यकता केवलम् अगोपुच्छ परिमाणाठक् इत्येव सूत्रमस्ति संख्याग्रहणं मास्तु इति धिया अत्र जिज्ञासा वर्तते संख्यायाः पृथग्ग्रहणं क्रियते न संख्या परिमाणमेव तत्र परिमाण पर्युदासेन पर्युदासः भविष्यति एवं तर्हि सिद्धे से यत् संख्यायाः पृथग्ग्रहणं करोति तद् ज्ञापयति आचार्यः अन्या संख्या अन्यत् परिमाणम् यद्यपि परिमाणग्रहणेन संख्यायापि ग्रहणं भवितुमर्हति तत्रापि मानविशेषस्य वाचकत्वात् इति वक्तुं शक्यते किन्तु तथा न भवितुमर्हति यतोहि संख्यायाः स्वरूपं भिन्नं भवति परिमाणस्य स्वरूपं भिन्नं भवति न परिमाणग्रहणेन संख्यायाः ग्रहणं भवितुमर्हति
एवं तर्हि सिद्धि सति यत् संख्यायाः पृथक् ग्रहणं करोति तज्ज्ञापयति आचार्यः अन्या संख्या अन्यत् परिमाणं वर्तते। प्रश्नः भवति एतस्य ज्ञापने किमपि प्रयोजनं सिद्ध्यति वा? किमेतस्य ज्ञापने प्रयोजनं? भाष्यकारः कथयति अपरिमाण विस्ताचित कम्बलेभ्यो न तद्धित दुःख इति सूत्रं वर्तते। तो द्वाभ्यां शताभ्यां क्रीता द्विशता त्रिभ्यः शतेभ्यः क्रीता त्रिशता एतानि अत्र उदाहरणानि सन्ति। अत्र द्विशता त्रिशता एते शब्दाः अत्र कृता वर्तन्ते। अत्र परिमाण पर्युदासेन पर्युदासः न भवति। अत्र यतो हि परिमाणवाचकः शब्दः कश्चन वर्तते, अतः परिमाण पर केवलम एवं उच्येत अर्हादगोपुच्छ दुगोपुच्छा परिमाणार्थक एवं परिमाण पर्युदासः भवति। परिमाण पर्युदाशात् संख्यायाः पर्युदासः न भवितुमर्हति, अतएव तत्र गणम् आवश्यकं वर्तते। द्वाभ्यां शताभ्यां क्रीता द्विशता त्रिशता अत्र आवश्यकं वर्तते। परिमाण पर्युदासेन एतेषां पर्युदासानां निषेधः न भवति। सामान्यरूपेण यदि पर्युदास शब्दस्य अन्यपि कश्चन अर्थविशेषः वर्तते, किन्तु अत्र पर्युदास शब्दः तस्य निषेधवाच्यत्वेन अत्र गृहीतः वर्तते। परमीयते अनेन इत्तत्परिमाणं क्रियाशब्दत्वात् परिमाण शब्दस्य संख्याया अपि परिच्छेद हेतुकत्वात् पृथक् ग्रहणं न कर्तव्यम् इति मत्वा अत्र प्रश्नः। एवं तर्हि अत्र प्रयोजनं तत्र युक्तं वर्तते। किं दीयते? उच्यते अत्र परिमाण परिदासेन परिदासो न भवति इति वक्तव्यम्। एतद् विषये अग्रे भाष्यकारः कथयति यद् एतच् ज्ञाप्यते तदस्य परिमाणं संख्यायाः संज्ञा संघ सूत्राध्ययनेषु इति विशेषणं न प्रकल्पते। परिमाणं या संख्या एवमेव इह च क्रीतवत् परिमाणात् इति संख्या विहितस्य प्रत्ययस्य अतिदेशः न प्रकल्पते इति प्रयोजनं वर्तते। शतस्य विकारः शत्यः शतिका साहस्रः इत्यस्य प्रयोगः एते सन्ति। यत्र अत्र तदस्य परिणिते परिमाणग्रहणं भिन्नतया गृहीतं वर्तते। संख्यायाः संज्ञा सूत्राध्ययनम् इत्यत्र तथा स्वरूप वर्तते। विशेषणत्वेन तत्र संख्या परिमाण विषये इति स्थितिर्नास्ति। इह च क्रीतवत् परिमाणात् इति संख्या विहितस्य प्रत्ययस्य देशो न प्रकल्पते। एवं शतस्य विकारः अत्रापि शब्देन अत्र शतस्य विकारः अत्र यत् प्रत्ययः न स्यात्। एवं रूपेण अत्र विचारः प्रवर्तते। अग्रे तावत् उच्यते तावदुच्यते यज्ञाप्यति आचार्यः अन्या संख्या अन्यत् परिमाणम्। एवं कश्चन यद् उच्यते तदा नैतद् ज्ञापक साध्यं भवति, यतो हि अन्या संख्या अन्यत् परिमाणं वर्तते। अतः तत्र एवं रूपेण तस्य विचारः न करणीयः भवति। तत्र तस्य विषयस्य तेन रूपेण तत्र कथनात् अत्र भाष्यकारः कथयति अन्या संख्या अन्यत् परिमाणं न्यायसिद्धम् एव एतत्। अयं सिद्धान्तः न्यायसिद्धः एव वर्तते। यत् संख्या भिन्ना परिमाणं भिन्नम्, अनयोः तत्र ऐक्यं नास्ति। तो एवं अग्रे उच्यते न्यायसिद्धमेव एतत् भेदमात्रं संख्यायाः यच्चेशीकान्तं यत्
च अपरिमाणम तस्रव संख्या भेद मात्रम ब्रवीति। संख्या किम करोति? भेद मात्रम ब्रवीति। यच्च ईशिकांतम यच्च अपरिमाणम तस्रवस्य संख्या भेद मात्रम बदति। तो एवं अथ च परिमाणम किं करोति? परिमाणम तो सर्वतः स्वस्वरूपम ग्राह्यते तेन सर्वतो मानम इति चातः परिमाणम सर्वतो मानम प्रथस्य समानाकृतेः न कुश्चित् विशेषः अत्र गम्यते ननु च न च उन्मत्तमानता कथितं वर्तते। तो एवं अग्रे तावत् विचारेण कथयति भाष्यकारः यत् प्रस्थस्य समानाकृतेः न कुतश्चित् विशेषः लभते विशेषः गम्यते। प्रस्थस्य समानाकृतेः प्रस्थस्य कुतश्चित् विशेषः न गम्यते न एवं रूपेण प्रतीयते एवं अत्र वक्तुं शक्यते। अग्रे तावत् अत्रोच्यते यत् अत्र प्रस्थस्य समानाकृते न कुतश्चित् विशेषः लभते न च उन्मानता अर्थात प्रस्थ शब्दादपि समानाकृते कुतश्चित् विशेषः लभते न च उन्मान शब्दात् लभते न परिमाण शब्दात् न प्रमाणतः अर्थात प्रमाणत्वेन अपि तस्य ग्रहणं भवति। तो एवं भूतः अत्र भूयान् विचारः वर्तते यतोहि समयः सञ्जातः अतः अत्र विरम्यते। अपरदिने एतस्य भाष्यस्य कैयटस्य नागेशस्य च कीदृशं व्याख्यानं वर्तते अग्रे च एतत्सूत्रस्य भाष्यं कीदृशम् एतद्विषये अपरदिने वयं विचारयिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।